कार्तिकेय स्तोत्रम। कार्तिकेय करुणामृतरासे कार्तिकेयत हृदा तव पूजा पूर्तये भवति वाञ्छितपङ्क्तेः कीर्तये च रचिता मनुजेन अत्यन्तपापकर्मा मत्तुल्यो नास्ति भूतले गुहभो पूरयसि यदि मदिष्टं चित्रलोकस्य जायते भूरि कारागृहस्थितं यच्चक्रे लोके समपि विधातारम् तमनुल्लङ्घितशेषनम् अनिशं प्रणमामि षण्मुखं मोदात् नाहं मन्त्रजपं ते सेवां सपर्यां वा नैसर्गिक्या कृपया मदभीष्टं पूरयासु तद्गुहवो निखिलानपि मम मन्तून् सहसेनैवात्र संशयः कच्चित् यस्मात् सहमानसुतत्वमसि कृपावारिधे षडास्य विभो यदि मद्विच्छित्तदाने शक्तिर्न स्थिति षण्मुख ब्रूषे तदन्मृतमेव स्यात्ते वाक्यं शक्तिं ददासि यत्पाणौ मयूरस्य पत्रे प्रलम्बं पदाब्जं ददानं ककुदेव्यतस्य परं च सुरेन्द्रस्य पुत्रस्य वल्या च पार्श्वद्वयं भासयन्तं षडास्यं भजेऽहम् विवेकं विरक्तिं शमादेशषट्कं मुमुक्षां च दत्त्वा षडाश्यास्सु मह्यं विचारे च बुद्धिं दृढां देहि वल्ली सुरेन्द्रात्मजा सृष्टवर्षन्नमस्ते सुरेशानपुत्री पुलिन्देशकन्या समाश्लिष्टपार्श्वं कृपावारिराशिम् मयूराचलाग्रे सदा वासशीलं सदानन्ददं नौमिं षड्वक्त्रमीशं स्वभकैर्महाभक्तितः पक्वदेहान् समानीय दूरात् पुरा स्थापितान्यः क्षणात् कुक्कुटादीन् पुनः प्राणयुक्तान् करोति स्मन्तं भावयेऽहं षडास्यम् रवजितपरपुष्टरव स्वरधिप पुत्रिमनोब्जशिशुभानो पुरतो भव मम शीघ्रं पुरहरमोदाब्धिपूर्णिमचन्द्र शतमखमुखसुरपूजित नतमतिदानप्रचण्डपदसेवा श्रितजनदुःखविभेदव्रतदृढकङ्कण नमोऽस्तु गुहतुभ्यं वृष्टिं प्रयच्छ षण्मुखमय्यपि पापे कृपां विधायसु सुकृतिषु करुणाकरणे का वा श्लाघा भवेत्तव भो महीजलद्यष्टतनोः पुराणं हरस्य पुत्रप्रणार्तिहारिन् प्रपन्नतापस्य निवारणाय प्रयच्छ वृष्टिं गुहषण्मुखासु पादाब्जनम्राखिलदेवताले सुधामसम्भूषितकम्भुकण्ठ सौदामनीकोटिनिभाङ्गकान्ते प्रयच्छ वृष्टिं गुहषण्मुखासु शिखिस्थिताभ्यां रमणीयमणिभ्यां पार्श्वस्थिताभ्यां परिसेव्यमानं स्वयं शिखस्तं करुणासमुद्रं सदा षडास्यं हृदि भावयेऽहं भूयाद्भूतै महतै भवतनुजनन चूर्णितक्रौञ्चशैलो लीलासृष्टाण्डकोटिः कमलभवमुखस्तूयमानात्मकीर्तिः वल्ली देवेन्द्रपुत्री हृदयसरसिजप्रातरादित्यपुञ्जः कारुण्यापारवारं निधिरगतनया मोदवारासि चन्द्रः इति श्रीशृङ्गेरि जगद्गुरु श्री सच्चिदानन्द शिवाभिनवनृसिंहभारती स्वामिभिः विरचितं श्रीकार्तिकेयस्तोत्रम्।